श्रीगुरुभ्यो नमः। हरि ओं। नेत्राजन्यः नेत्राय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वेंकटेशनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षिताय नमः नरसिंहाय नमः अच्युताय नमः धनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तो भूतपिशाचाः येते भुम्बालकाः येते श्रमविरोधेन ब्रह्मकर्मसमारभेत्। ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। श्री भगवदाग्नेय भगवत्रीत्यर्दन्तवे सोपने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमान् श्रीप्लवनाम संवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं विशेषनिष्ठाय अस्यास्य गोत्रस्नास्य गौतमस्य गोत्रस्य गोपालाचरणस्य सत्यवतीनान्यस्य यामिनीनान्यस्य धामिनीनान्यस्य सहकुटुम्बानां गौतमस्य गोत्रस्य मणिरामाचार्यनान्यस्य लक्ष्मीनरसिंहानां सहकुटुम्बानां गौतमस्य गोत्रस्य कृष्णमाचार्यनान्यस्य सूर्यमणिनान्यस्य ऐश्वर्यानान्यस्य हेमन्तनान्यस्य सहकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदीपनान्यस्य कल्याणीनान्यस्य अक्षितालक्ष्मीनान्यस्य ऋतिकानान्यस्य सहकुटुम्बानां सनातनगोत्रस्य अशोकचार्यनान्यस्य लक्ष्मीबाईनान्यस्य सन्तोषकुमारनान्यस्य नवज्योतिनान्यस्य कार्तिकेयनान्यस्य भानुप्रियानान्यस्य स्वातीनान्यस्य सहकुटुम्बानां उपनीलगोत्रस्य अशोक्यादवनान्यस्य रूपालीनान्यस्य कौशिकनान्यस्य तोरल्यादवनान्यस्य सहकुटुम्बानां सुपर्णसगोत्रस्य चन्द्रमूर्तिनान्यस्य वैशालीनान्यस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारेड्डन्यस्य श्रीदेवीनान्यस्य साईमनस्विनान्यस्य साईमनोज्रानन्यस्य सहकुटुम्बानां निरसालगोत्रस्य नारायणानन्दस्य अन्नपूर्णानन्दस्य शशाङ्कसाईनन्दस्य कृष्णासाईनन्दस्य सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनन्दस्य उमानन्दस्य साईप्रीतं रेड्डन्दस्य सहकुटुम्बानां इरिकिनोलगोत्रस्य शरच्चन्द्रारेड्डन्दस्य सुप्रियानन्दस्य विवेकानन्दस्य भगवान् रेड्डिनन्दस्य शोभानन्दस्य सहकुटुम्बानां वर्धनोलगोत्रस्य हर्षवर्धन रेड्डिनन्दस्य मनीषानन्दस्य नरसिंहारेड्डन्दस्य इन्दुमतीनन्दस्य सहकुटुम्बानां साख्यानन्दगोत्रस्य श्रीशरणनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनौषानन्दस्य हरेगानन्दस्य श्रीनाथनन्दस्य स्रवन्तीनन्दस्य सहस्रनन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां चरकुनोलगोत्रस्य महिपालरेड्डनन्दस्य मञ्जुलानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानन्दस्य सहकुटुम्बानां समरसेनगोत्रस्य मनोचरीनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटानन्दस्य सहकुटुम्बानां धामर्लगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अपोनस्य गोत्रस्य वंशीकृष्णानन्दस्य हिमजानन्दस्य सहकुटुम्बानां वैद्युतिमहर्षिगोत्रस्य विजयकुमारनन्दस्य कल्याणीनन्दस्य विष्णुवर्धिकानन्दस्य हिमांशूर्यानन्दस्य सहकुटुम्बानां विपरिशट्टगोत्रस्य विकासनन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवनन्दस्य सहकुटुम्बानां
अक्षतलपत्रस्य भानुशङ्करनायडुनन्दस्य अनितानायडुनन्दस्य रवि आनन्दनायडुनन्दस्य अनेशानायडुनन्दस्य सहकुटुम्बानां मिगुलपालपत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवनन्दस्य सहकुटुम्बानां पिम्बल्लपत्रस्य नागवेंकट संदीप नंदस्य मौनिका नंदस्य ज्ञानचैतन्य नंदस्य वेंकटराव नंदस्य श्यामला नंदस्य सहकुटुम्बानां क्षणकुलपत्रस्य नरेश नंदस्य नागराणी नंदस्य मनेश्वर नंदस्य सात्विक नंदस्य मन्वित नंदस्य मनम्मा नंदस्य सहकुटुम्बानां पैडपालपत्रस्य बाबूराव नंदस्य शिवकुमारी नंदस्य कृष्णकिरण नंदस्य विनय कार्तिक नंदस्य दीप्ति माधुरी नंदस्य कियान नंदस्य रोहिता नंदस्य सहकुटुम्बानां पशुपतिलपत्रस्य सत्यनारायण नंदस्य चंद्रकला नंदस्य नवीन कुमार नंदस्य सुनीता नंदस्य सहर्ष नंदस्य लक्ष्मी नंदस्य सहकुटुम्बानां यादकुलपत्रस्य मोहन रेड्डी नंदस्य वाणी नंदस्य ऋषिकेश रेड्डी नंदस्य सहकुटुम्बानां चिरकुनलपत्रस्य महिपाल रेड्डी नंदस्य वेणुगोपाल रेड्डी नंदस्य उमादेवी नंदस्य हर्षवर्धन रेड्डी नंदस्य हरिवर्धन रेड्डी नंदस्य सहकुटुम्बानां पशुपतिलपत्रस्य शिवप्रसाद नंदस्य स्वाति नंदस्य सौरतेजा नंदस्य सुब्बाराव नंदस्य वेंकटरमण नंदस्य सहकुटुम्बानां भारद्वाजगोत्रस्य वनिराम नंदस्य शेषो नंदस्य वेंकट श्रीकांत नंदस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य नरेंद्र गौड़ नंदस्य अनिता नंदस्य शशिधर गौड़ नंदस्य सतीश गौड़ नंदस्य सुचरिता नंदस्य आदित्य गौड़ नंदस्य कृतिका नंदस्य विनय कुमार गौड़ नंदस्य अवंतिका नंदस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीधर गौड़ नंदस्य राधिका नंदस्य सौम्या नंदस्य विजयसाई गौड़ नंदस्य राजा नंदस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य नागभूषण गौड़ नंदस्य सौरभ नंदस्य साहित्य गौड़ नंदस्य संगीता नंदस्य सहकुटुम्बानां जगदाभरण गोत्रस्य वेंकटरमणमूर्ति नंदस्य अरुणा नंदस्य फल्गुनी नंदस्य सहकुटुम्बानां रामानुजगोत्रस्य संदीप नंदस्य श्रावणी नंदस्य रियांजनं सहकुटुम्बानां बाष्पंद ब्रह्मरजगोत्रस्य नागराजो नंदस्य श्रीलता नंदस्य शिवकुमार नंदस्य आकांक्षानं सहकुटुम्बानां रविकुलगोत्रस्य चंद्रमौली नंदस्य बकुला देवी नंदस्य पृथ्वी नंदस्य सुष्पा नंदस्य निर्वीनं सहकुटुम्बानां नागस्य गोत्रस्य शांति स्वरूप पात्र नंदस्य प्रवाली नंदस्य यानं सहकुटुम्बानां मधुरपाल गोत्रस्य सुधा आकर रेड्डी नंदस्य सरोजा नंदस्य मिथुनकुलगोत्रस्य ईश्वरनं सत्यवती नंदस्य लोकेश नंदस्य नंदिता नंदस्य गुरुचरण नंदस्य मिहिरा नंदस्य किशोर नंदस्य श्रीलता नंदस्य निखिला नंदस्य निकिता नंदस्य गांधी नंदस्य नीतू नंदस्य यथेश्री नंदस्य सहकुटुम्बानां मातृयशगोत्रस्य सूर्यनारायण मूर्ति नंदस्य करुणाश्रीनं सहकुटुम्बानां कौंडिन्यगोत्रस्य कनकराज नंदस्य सीता नंदस्य ऋत्विक नंदस्य साई रक्षिता नंदस्य सहकुटुम्बानां जिलकरगोत्रस्य भवन कुमार नंदस्य पद्मावती किरणमय नंदस्य सान्वीनं सहकुटुम्बानां वशिष्ठ महाराजगोत्रस्य किरण कुमार नंदस्य प्रियांका नंदस्य इक्षिता नंदस्य जयरामनं सहकुटुम्बानां दक्षिण महाबलिगोत्रस्य शंकर नंदस्य लक्ष्मीदेवी नंदस्य मनोहर नंदस्य भानुतेजा नंदस्य मिहिरा नंदस्य गौतम नंदस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य चित्रानं सुवर्णनं संहितानं चरितानं सहकुटुम्बानां वार्धुरसगोत्रस्य सांबशिवदीपक नंदस्य शैलजा नंदस्य श्राव्या नंदस्य श्रुति नंदस्य प्रभादेवी नंदस्य सहकुटुम्बानां वशिष्ठ महाराजगोत्रस्य साई दिनेश नंदस्य श्रावणी नंदस्य श्रीहरनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहन दाव नंदस्य रेणुका नंदस्य साई दीक्षा नंदस्य प्रीति नंदस्य सहकुटुम्बानां चंद्रकुलगोत्रस्य संतोष कुमार नंदस्य रचिता नंदस्य वेंकटम्मानं सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामाचार्य नंदस्य माधवी नंदस्य सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनन्दस्य रामानिदानं सहकुटुम्बानां मातृगोत्रस्य एयं वंशनन्दस्य लक्ष्मी दिव्यानन्दस्य लक्ष्मी रक्षणं सहकुटुम्बानां निरोधगोत्रस्य रवीन्द्रनन्दस्य सुभाष निहारकरेड्डन्दस्य कार्तिकरेड्डन्दस्य रामसुब्बारेड्डिनन्दस्य नागलक्ष्मणं सहकुटुम्बानां कष्टपरिशिवदस्य अभिषेकं सहकुटुम्बानां कश्यपरिशिवदस्य प्रवीण कुमार नंदस्य उमानन्दस्य ऋत्विकनन्दस्य मानसनं सहकुटुम्बानां मुत्यमेडिगोत्र सरोजिनी भाईनन्दस्य भाग्यानन्दस्य श्रीनिवासनन्दस्य कवितानं सिद्धार्थनं सहस्रनं सहकुटुम्बानां कमलाजगोत्रस्य इंदिराभाईनन्दस्य मोहन जोगनसुतिनं अभिषेकं सहकुटुम्बानां बोलिगोत्रस्य
राजेन्द्रनन्दस्य निर्मलानन्दस्य नितीशनन्दस्य गणेशं सह कुटुम्बानं गुरुदारगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य धित्रिनन्दयां सह कुटुम्बानं भारतगोत्रस्य दत्तुषानन्दस्य उमानन्दस्य विनायकनं सह कुटुम्बानं मार्कण्डेयगोत्रस्य श्रीकान्तनन्दस्य महेश्वरीनन्दस्य अक्षितनन्दस्य आरुषं सह कुटुम्बानं सोलोगोत्रस्य दिक्ष्पानाथ प्रताप्यादनं सदनं श्रीकान्त दीक्षितादनं सह कुटुम्बानं पशुपतिगोत्रस्य अशोककुमारनन्दस्य शारदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य धियानन्दस्य स्निग्धानन्दं सह कुटुम्बानं पाण्डुरगोत्रस्य बालकृष्णानन्दस्य मञ्जुलानन्दस्य नीरजानन्दस्य तेजस्विनन्दस्य मेधस्विनन्दस्य देवंशं सह कुटुम्बानं वडगरस्गोत्रस्य सत्यवतीदेवीनन्दस्य हरिकुमारनन्दस्य श्रीगौरीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पारसाधनन्दस्य रम्यस्वातिनन्दस्य श्रीरामनन्दस्य सह कुटुम्बानं गोकर्णगोत्रस्य दयानंद यादवनन्दस्य वरलक्ष्मीनन्दस्य पारीसनन्दनन्दस्य नागराज यादवनन्दस्य सह कुटुम्बानं बुलमालगोत्रस्य रोशननन्दस्य इंदुनन्दस्य अक्षितानन्द निष्ठानन्द सह कुटुम्बानं कन्नूरगोत्रस्य साईकिरणनन्दस्य प्रतिभानन्दस्य षण्मुखानन्दनं सह कुटुम्बानं गोत्रगोत्रस्य नरसिंहानन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरनन्दस्य लतानन्दस्य सह कुटुम्बानं भूषणगोत्रस्य गीताश्रीनन्दस्य राजनन्दस्य चन्द्राहनं पुनर्नवीनं सह कुटुम्बानं भारतगोत्रस्य रतनबालनन्दस्य संध्याराणीनन्दस्य ऐश्वर्यानन्दस्य हर्षितानन्दस्य कार्तिकेयराजनं सह कुटुम्बानं जमदग्निगोत्रस्य शङ्कररावनन्दस्य शोभाराणीनन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्दस्य श्रियानन्दं सह कुटुम्बानं सौम्यगोत्रस्य जयरामगौडनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धनं सह कुटुम्बानं चन्द्रपालगोत्रस्य हरिप्रसादनन्दस्य ज्योतिनन्दस्य जितेन्द्रप्रसाद विनीतप्रसादनं सह कुटुम्बानं परशुरामगोत्रस्य जयकुमारनन्दस्य लतादेवीनन्दस्य रुद्रनन्दस्य हरिनन्दं सह कुटुम्बानं कौण्डिन्यगोत्रस्य वासुगौडनन्दस्य काव्यानन्दस्य प्रणवनन्दस्य शस्त्रनं सह कुटुम्बानं अरुणगोत्रस्य हनुमन्तरावणन्दस्य लक्ष्मीनन्दस्य पार्थानन्दस्य स्वातिनन्दस्य रुक्मिणन्दस्य हरिजनं सह कुटुम्बानं धनगोत्रस्य रघुचार्यनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य मोहननन्दस्य चन्द्रचार्यनन्दस्य सह कुटुम्बानं धनाधनगोत्रस्य लोकश्रीनन्दस्य अरुणनन्दस्य वन्दनानन्दस्य देवमानं सह कुटुम्बानं पुरन्दरगोत्रस्य कोडीश्वररावनन्दस्य शेषकुमारीनन्दस्य वेङ्कटसायीनन्दस्य हर्षितानन्दस्य सह कुटुम्बानं गार्गेयगोत्रस्य संध्याराणीनन्दस्य रवीनन्दस्य भास्करनन्दस्य सह कुटुम्बानं पालकेयगोत्रस्य सोमयानन्दस्य रूपादेवीनन्दस्य शरण्यनन्दस्य नितीशानन्दस्य विनीशानन्दस्य सह कुटुम्बानं शिवगोत्रस्य साईकिरणनन्दस्य हेमलतानन्दस्य शैलजानन्दस्य पद्मानन्दस्य सह कुटुम्बानं मधुरपालगोत्रस्य सुधाकररेड्डिनन्दस्य सरोजानन्दस्य वंशीकृष्णानन्दस्य हरिदिव्यानन्दस्य स्वरादेवीनन्दस्य अयूखानन्दस्य सह कुटुम्बानं टङ्गुटूरुगोत्रस्य वरुणकुमाररेड्डिनन्दस्य सुष्मानन्दस्य तन्विहानन्दस्य मदन्मोहनरेड्डिनन्दस्य गोलक्ष्मीदेवीनन्दस्य सह कुटुम्बानं कौण्डिन्यगोत्रस्य धनचक्रगौडनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनगौडनन्दस्य सह कुटुम्बानं जनार्दनगोत्रस्य सिद्धार्थनन्दस्य प्रियदर्शिनन्दस्य शोभाराणीनं सह कुटुम्बानं मधुरगोत्रस्य रामभूपालरेड्डिनन्दस्य श्रावणीनन्दस्य गोवर्धनरेड्डिनन्दस्य विजयलक्ष्मीनं सह कुटुम्बानं मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य विनीतनन्दस्य प्रत्युषानं सह कुटुम्बानं कोम्बनूर्लगोत्रस्य अच्युतारेड्डिनन्दस्य पद्मानन्दस्य राजेश्वरीनन्दस्य अमृतानन्दस्य सह कुटुम्बानं पेदबालगोत्रस्य रविशङ्करनन्दस्य रजनीनन्दस्य उमामहेश्वरनन्दस्य विजयलक्ष्मीनन्दस्य सह कुटुम्बानं वसिष्ठगोत्रस्य विश्वनाथरवीन्द्रनन्दस्य निर्मलानन्दस्य अभिजितं सह कुटुम्बानं भारद्वाजगोत्रस्य मधुनारायणस्य निखिलानन्दं सह कुटुम्बानं काश्मीरगोत्रस्य रमादेवीनन्दस्य मनोजानन्दस्य सूर्यरावनन्दस्य सह कुटुम्बानं कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पन्नम राजू शर्मानन्दस्य मीनाक्षी देवीनन्दस्य सह कुटुम्बानं टङ्गुटूरुगोत्रस्य संतोषरेड्डिनन्दस्य उषाश्रीनन्दस्य हंसिनीरेड्डिनन्दस्य सह कुटुम्बानं कौण्डिन्यगोत्रस्य वसन्तगौडनन्दस्य साईज्योतिनन्दस्य दीपांशुनन्दस्य रक्षितनन्दस्य सावित्रीनन्दस्य सह कुटुम्बानं मुनुगोडगोत्रस्य वीरप्रवीणनन्दस्य चैतन्यनन्दस्य आरुष्टनन्दस्य निर्वाणनन्दस्य सह कुटुम्बानं
शिवगोत्रस्य सेन्थिल्कुमारस्य स्टेल्लानाम्यस्य सूर्यकुमारस्य कार्तिकेयनाम्यस्य सहकुटुम्बानां नागेन्द्रमहाश्वत्रस्य अजितकुमारनाम्यस्य मनीषानाम्यस्य रेणुकानाम्यस्य धीरनाम्यस्य ध्रुवनाम्यस्य गौतमकुमारनाम्यस्य सहकुटुम्बानां गौतमस्वत्रस्य फणिकुमारनाम्यस्य सौजन्यनाम्यस्य वेङ्कटनागरितेशं सहकुटुम्बानां सुरेखगोत्रस्य राजेन्द्रनाम्यस्य सुरेखनाम्यस्य शिवरामकृष्णप्रसादनाम्यस्य बालाजीप्रसादनाम्यस्य कलावतीनाम्यस्य सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनाम्यस्य वाणीनाम्यस्य सृजनवर्मनाम्यस्य लक्ष्मीश्रुतिनाम्यस्य जयानाम्यस्य रोशिनां सहकुटुम्बानां वशिष्ठगोत्रस्य वेङ्कटसोमराजुनाम्यस्य शिल्पानाम्यस्य धियानाम्यस्य अर्जुनां सहकुटुम्बानां श्रीवत्सगोत्रस्य जगन्मोहननाम्यस्य भावनं सायमानस्य भारतनाम्यस्य सहकुटुम्बानां राजनानगोत्रस्य श्रीकल्याणनाम्यस्य सुधारणं श्रीवैष्णवं सहकुटुम्बानां राजनानगोत्रस्य श्रीकल्याणनाम्यस्य सुधारणिनाम्यस्य श्रीवैष्णवीनाम्यस्य सहकुटुम्बानां रेणुगोत्रस्य अश्वन्रेड्डिनाम्यस्य पावनिनाम्यस्य टीनारेड्डाम्यस्य रेणाश्रीनां सहकुटुम्बानां विजयगोत्रस्य राकेशनाम्यस्य सहकुटुम्बानां कोणानगोत्रस्य दुर्गाप्रसादनाम्यस्य सुब्बलक्ष्मीनाम्यस्य यशवन्तवेङ्कटसायिकुमारनाम्यस्य शानिका गौरप्रियानां सहकुटुम्बानां सुवर्णगोत्रस्य अग्निमित्रनाम्यस्य श्रुतिनाम्यस्य आरुष्टाम्यस्य ज्ञानेश्वरं दत्तमानं सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनाम्यस्य बबीतानाम्यस्य गुणाद्यानाम्यस्य गुणवर्धनं सहकुटुम्बानां परिगोत्रस्य अनिलकुमारनाम्यस्य सत्यस्वप्नानाम्यस्य दीक्षानाम्यस्य सुवंशिकानाम्यस्य चन्द्रकलानां सहकुटुम्बानां चरुकुलगोत्रस्य मोहनरेड्डिनाम्यस्य जितानाम्यस्य श्रीलवणीन्द्रनाम्यस्य श्रीलक्ष्मणनाम्यस्य राजारेड्डिनाम्यस्य सहकुटुम्बानां कमण्डलगोत्रस्य रङ्गయ్య गौर्णाम्यस्य रङ्गम्मानाम्यस्य साईराम गौर्णाम्यस्य तुलसीनां सहकुटुम्बानां सिरिचट्टगोत्रस्य वेङ्कटगुरुचरन् कार्तिकनाम्यस्य मधुरिमानाम्यस्य महालक्ष्मी साईदूतीनाम्यस्य श्रीनिवासरावणाम्यस्य सत्यवतीनां सहकुटुम्बानां गाप्रवेणिगोत्रस्य राजयानाम्यस्य अंजम्मानाम्यस्य कृष्णानाम्यस्य अंगामणिनाम्यस्य श्रीकान्तनाम्यस्य मुरळीनाम्यस्य ज्योत्स्नानाम्यस्य सहकुटुम्बानां कचिकामगोत्रस्य राधाकृष्णनाम्यस्य मतानाम्यस्य दीपकनाम्यस्य वैशालीनाम्यस्य वेङ्कटरावणाम्यस्य लीलानाम्यस्य सहकुटुम्बानां पद्मरेड्डिगोत्रस्य श्रीकान्तनाम्यस्य श्रीकान्तनाम्यस्य ममतानाम्यस्य श्रेयान्नाम्यस्य मुकुन्दनाम अनुराधानं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासराजुनाम्यस्य कृष्णकुमारेणाम्यस्य ऋषिकेशनाम्यस्य श्रीलक्ष्मीनाम्यस्य नवीननाम्यस्य अभिज्ञानं सहकुटुम्बानां रेसडगोत्रस्य चन्द्रशेखरेणाम्यस्य मालिनाम्यस्य सायकृष्णेन वज्रमानं सहकुटुम्बानां बालदेवगोत्रस्य पुल्लयनाम्यस्य हेमलतानां सिद्धार्थसहितं भारतं सूर्यजनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौणाम्यस्य रजितानाम्यस्य हर्षवर्धनाम्यस्य परिणयनं सहकुटुम्बानां गिरिशट्लगोत्रस्य प्रभाकरेड्डाम्यस्य वाणीश्रीनाम्यस्य नाग ईश्वरेड्डं सहकुटुम्बानां कौण्डिन्यमुनिगोत्रस्य नरसिंहनं सुमित्रलक्ष्मी गीतनं च वेदनम् आराध्यनं सहकुटुम्बानां पुलिगोल्लगोत्रस्य दोड्लवेङ्कटेश्वरनाम्यस्य वेङ्कटरत्नं रमेशं सहकुटुम्बानां जनार्दनगोत्रस्य श्रीनिवासनाम्यस्य पूर्णिमानाम्यस्य राहुलनाम्यस्य रम्यसेनं सहकुटुम्बानां बलिशट्टगोत्रस्य वेङ्कटेश्वरनाम्यस्य लक्ष्मणस्य वेङ्कटचितनं सहकुटुम्बानां मुराबलगोत्रस्य विजयकुमारनाम्यस्य नागलक्ष्मणाम्यस्य सन्तोषकुमारनाम्यस्य अनुशनं सन्नश्रेयानं सायकलं राजेश्वरनं सहकुटुम्बानां गुण्डकुलगोत्रस्य नागराजनाम्यस्य कृष्णवेणनाम्यस्य नीतनाम्यस्य अक्षितनाम्यस्य भ्रमराम्बनाम्यस्य सहकुटुम्बानां गिरिराजगोत्रस्य श्रीनिवासरावणाम्यस्य धनलक्ष्मीनाम्यस्य आदित्यनाम्यस्य पारसारथनाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य सुनीलनाम्यस्य श्रीकलानाम्यस्य धीरजनाम्यस्य अञ्जनानाम्यस्य सहकुटुम्बानां विघ्नेश्वरस्य विजयगोपालनाम्यस्य लक्ष्मीकुमारनाम्यस्य शरच्चन्द्रनाम्यस्य लास्यनाम्यस्य सिद्धाञ्जलीन्द्रनाम्यस्य सहकुटुम्बानां सतीश्वरगोत्रस्य नागभूषणाम्यस्य ललितानाम्यस्य वीरेन्द्रनाम्यस्य सुमनश्रीनाम्यस्य आश्रितनाम्यस्य अनीष्टाम्यस्य आद्यानाम्यस्य यानां सहकुटुम्बानां देवगोत्रस्य कुमारबाबुनाम्यस्य प्रशान्तनाम्यस्य यजुर्वेदकुमारनाम्यस्य वेङ्कटरमणानाम्यस्य आनन्दमानं सहकुटुम्बानां संगमगोत्रस्य मधुसूदनरावनाम्यस्य पद्मावतीनाम्यस्य हरिप्रसादनाम्यस्य मञ्जुरानाम्यस्य नटनानाम्यस्य चन्द्रप्रकाशनाम्यस्य देवशानं सहकुटुम्बानां
पैडिपालगोत्रस्य अमरेंद्र रेड्डी नंदिस्य लिंगारेड्डी नंदिस्य वसुमती नंदिस्य विजय भास्कर रेड्डी नंदिस्य हरिप्रिय धर्मेंद्र मंदिर जयकुमार गोत्रस्य किरण कुमार नंदिस्य माधवी नंदिस्य चिन्मयायतन लिंगम सुभद्रन जयकुमार भारतर गोत्रस्य लिंगम नंदिस्य लावण्य नंदिस्य अंजना नंदिस्य मणिहास नंदिस्य सहकुटुंबान चंडेश्वर गोत्रस्य विवेकानंद नंदिस्य लीलावती नंदिस्य विक्रांत नंदिस्य पद्मिनी नंदिस्य मनस्वी नंदिस्य हर्षिल नंदिस्य सहकुटुंबान वेणुल गोत्रस्य माधवन सहकुटुंब दलाड गोत्रस्य शेखर नंदिस्य ललित नंदिस्य तीक्षण सहकुटुंब कपिल महाराजस्य राजेश्वर नंदिस्य पुष्प नंदिस्य अभिषेक नंदिस्य ऋतिक सहकुटुंब मात्रे गोत्रस्य वेंकट गोपालकृष्ण सत्यनारायण वेंकटेश्वर चित्रण सुब्रह्मण्य लीलाहरिजन जयकुमार मार्गण्य गोत्रस्य श्रीनिवास नंदिस्य मालती नंदिस्य लक्ष्मीकानंद जयकुमार भद्रनाथ गोत्रस्य साईनाथ नंदिस्य माधवीनाथ जयकुमार कलांज गोत्रस्य समेन्द्र नंदिस्य शोभा नंदिस्य हर्षद नंदिस्य आयका नंदिस्य जयकुमार राधिकानंद जयकुमार मार्कंडे गोत्रस्य श्रीनिवास नंदिस्य मालती नंदिस्य लक्ष्मीकानंद जयकुमार बैडिपाल गोत्रस्य वरसाई कृष्ण नंदिस्य वेंकटरमण नंदिस्य दुर्गा लक्ष्मी नंदिस्य मणिकंठा नंदिस्य नागलक्ष्मी नंद जयकुमार भार्गवेश्वरस्य वंशी कृष्ण नंदिस्य ललितानंद जयकुमार काश्यपस्य गोत्रस्य पट्टाभि रामाराव नंदिस्य बालसरस्वती नंदिस्य रविकुमार नंदिस्य लक्ष्मी नंदिस्य आदित्यराम नंदिस्य जयकुमार देशल गोत्रस्य रसया नंदिस्य ललिता नंदिस्य वरुण कुमार नंदिस्य तरुण नंदिस्य वंदना नंदिस्य जयकुमार अक्षंद्र गोत्रस्य सुब्रह्मण्य नंदिस्य पल्लवी नंदिस्य नव्यश्री नंदिस्य साईचरण नंदिस्य जयकुमार विनायक गोत्रस्य श्रीनिवास नंदिस्य दिव्य नंदिस्य वरुण जयकुमार चंडेश्वर गोत्रस्य अशोक नंदिस्य प्रेमलता नंदिस्य राहुल नंदिस्य राकेश नंदिस्य शारदा नंदिस्य विमला कुमार नंदिस्य दिवाकर नंदिस्य निदानंद जयकुमार बसवेश्वर गोत्रस्य रमेश कुमार नंदिस्य सुवर्ण नंदिस्य कार्तिक नंदिस्य सहकुटुंब तुम्बेदर गोत्रस्य कृष्णय नंदिस्य निर्मला नंदिस्य शिवानी नंदिस्य सहकुटुंबान मातृ गोत्रस्य आदित्य नंदिस्य निहारिका नंदिस्य सहकुटुंबान जयगोल गोत्रस्य श्रीधर रेड्डी नंदिस्य प्रसन्न लक्ष्मी नंदिस्य संतोष रेड्डी नंदिस्य जयेश रेड्डी नंदिस्य सहकुटुंबान सोलोल गोत्रस्य महेंद्र यादव नंदिस्य उमाराणी नंदिस्य स्नेहा नंदिस्य साई शरण नंदिस्य मनोज नंदिस्य मल्लिकार्जुन नंदिस्य पद्मा नंदिस्य सहकुटुंबान कौशिक गोत्रस्य अलोक कुमार नंदिस्य संगीता कुमारी नंदिस्य कुमारी नंदिस्य प्रियांशनं सहकुटुंबान देवच गोत्रस्य सूर्यकुमार नंदिस्य उषा नंदिस्य महातीनंद संदीप नंद सहकुटुंबान सनातन गोत्रस्य बालायनंद जनाभव नंदिस्य आनंद नंदिस्य योजने नंदिस्य कनु श्रीलक्ष्मी नंदिस्य नवमिका श्रीलक्ष्मण सहकुटुंबान वेदरस गोत्रस्य रामकृष्ण सीतालक्ष्मण श्रीलक्ष्मण सहकुटुंबान श्रीलक्ष्मी नंदिस्य नंबरन सहकुटुंबान आर्यकुमार गोत्रस्य वेंकटस्वामी नंदिस्य पद्मावती नंदिस्य नित्यश्री नंदिस्य आदित्य नंदिस्य संजम्मा नंदिस्य लिंगप्पन सहकुटुंबान मनंदेश गोत्रस्य रतन नंदिस्य राजेश्वरन सहकुटुंब नक्षत्र गोत्रस्य नरसिंहराव नंदिस्य स्वप्ना नंदिस्य लक्ष्मीकांत नंदिस्य हेमंत नंदिस्य लक्ष्मी साई नंदिस्य शारदा सहकुटुंबान वेंडी रेगुल गोत्रस्य वेंकट रेड्डी नंदिस्य श्रीदेवी नंदिस्य मम्मितन सहकुटुंब देशल गोत्रस्य राघवेश्वरराव नंदिस्य रमादेवी नंदिस्य रवि कृष्ण नंदिस्य दयादेवी नंदिस्य धन्विनागसाई श्रीनंद सहकुटुंब त्रिपुटिचक्र गोत्रस्य वेणुमाधव नंदिस्य मोहिनी चंद्र नंदिस्य नित्यसाई श्री नंदिस्य जयत्र साई श्री सहकुटुंब अमृतश्वरस्य श्रीनिवास नंदिस्य महेंद्र साई कृष्ण अग्रहणं सहकुटुंबान काशीपरेश्वरस्य निखिल नंदिस्य अनुशरण सहकुटुंब बालप्रभोत्रस्य महेंद्र रेड्डी नंदिस्य गीता नंदिस्य ऋषिक रेड्डी सहकुटुंब चंडोश्वरस्य रवि नंदिस्य राधिका नंदिस्य वीनाश नंदिस्य वीरास्वामी नंदिस्य लक्ष्मीनाथ सहकुटुंबान शिवगोत्रस्य शंकरराजु नंदिस्य शैलजा नंदिस्य ओंकार नंदिस्य शिवानी नंदिस्य सहकुटुंबान गोत्रस्य वेंकट नारायण नंदिस्य सावित्री नंदिस्य यतिराज श्रीनिवास नंदिस्य मोहिनी नंदिस्य सहकुटुंबान बैडिपाल गोत्रस्य कोटा वीर वेंकट सत्यनारायण नंदिस्य श्री लक्ष्मी नंदिस्य साई दुर्गा प्रसाद नंदिस्य वेंकट देवानंद सहकुटुंब नागेश्वर गोत्रस्य श्रीनिवास नंदिस्य
स्वातिराणिनन्दस्य शिखानन्दस्य ऋषिकानन्दरमणं सत्यकरमुदेश्वरस्य पाण्डुप्रकाशनन्दस्य नागरेखानन्दस्य योगानन्दस्य पाण्डुनन्दस्य आद्यमनन्तरमणं नक्षत्रगोत्रस्य भिक्षपतिनन्दस्य सत्यम्मानन्दस्य श्यामकुमारनन्दस्य साईकुमारनन्दस्य स्वातिनन्द सहकुटुम्ब गारिगोत्रस्य श्रीनिवासनन्दस्य वसन्तानन्दस्य निहितानन्दस्य नितिनसायनं सहकुटुम्बनं गुणापरमगोत्रस्य सायुनन्दस्य लक्ष्मीनन्दस्य हेमन्तप्रसादनन्दस्य नन्दिनन्दस्य साईगिरिधरनन्दस्य संगीतानन्दस्य सहकुटुम्बनं कौण्डिन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेशनन्दस्य मंजुलानन्दस्य लक्ष्मीप्रसन्ननं सहकुटुम्बं भद्रगोत्रस्य स्वप्नानन्दस्य नागचन्द्रनन्दस्य नितिन्नन्दस्य सहकुटुम्बनं श्री भगवताग्नेय भगवद्गीतेर्थं राजसन्ध्यां श्री देवी पशुदेवतार्चनं करिष्ये श्री देवी पशुदेवता पूजान्तकरिष्ये ओं ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमस्ते श्रीमात्रे नमः ध्यायामि ध्यानसमर्पयामि आवाहयामि नवरत्नगजसिंहासनार्थम् अक्षतानि समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि वस्त्रार्थं पुष्पाणि समर्पयामि ओं श्रीमात्रे नमः यज्ञोपेतार्थम् अलङ्करणार्थम् अक्षतानि समर्पयामि ओं श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये ओं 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 प्रकृते नमः विकृते नमः विद्याय नमः श्रद्धाय नमः भगवत्यै नमः द्रव्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः जये नमः स्वाहाय नमः प्रधाय नमः प्रधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्म्यै नमः नित्यपुष्टाय नमः प्रदावर्ये नमः आदित्ये नमः नित्ये नमः दीप्त्याय नमः वसुधाय नमः वसुधारिण्ये नमः कमलाय नमः कान्ताय नमः कामाक्षे नमः क्रोधसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनघाय नमः अनोगाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः तुष्टये नमः दारिद्र्यनाशिन्ये नमः प्रतिपुष्करिण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रियै नमः भास्कर्ये नमः बिल्वनिलयाय नमः परारोहाय नमः अश्विन्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः अनान्यगर्त्ये नमः विद्यये नमः प्रेणसौम्याय नमः जपवेस्वगदानन्दाय नमः वरलक्ष्म्यै नमः वसुप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मङ्गलादेव्यै नमः विष्णुवक्षस्थलस्थिताय नमः नारायण नमाश्रिताय नमः दारिद्र्यसञ्चिन्ये नमः नमोभद्रवार्ये नमः नवगर्जाय नमः महाकाल्ये नमः ब्रह्मविष्णुशिवात्मकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् धूपं मनस्पत्यर्पवेदं श्रीमात्रे नमः धूपमाग्रापयामि साक्षात् दीपं दर्शय नैवेद्यं ॐ भूर्भुवस्सुवः नैवेद्यं ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं धियो यो नः प्रचोदयात् तं प्रक्षाल्यामि शुद्धा आचमनीयं श्रीमात्रे नमः ताम्बूलम् ताम्बूलं समर्पयामि कर्पूरनीराजनम् ॐ सम्राट आचमनीयं समर्पयामि मंत्रपुष्पं राजाधिराजाय प्रसन्नदाहिने नमो वयं वै श्रवणाय कुर्महे समेङ्गामाङ्गामगामाय मश्चं गामेश्वरो वै
श्रवणो ददातु कुबेराय वैष्णवनाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःस्थलति भूतेषु गुहायां विश्वमूर्तिशतं मेघ्नस्वं वषट्कारस्वमिन्द्रस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं ज्योतिरसमृतं ब्रह्मभूर्भुवस्वरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्माणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवं वेदोक्तसुवर्णदिव्य मंत्रपुष्पं समर्पयामि प्रदक्षिणनमस्कार काष्ठाङ्ग नमस्कार अपराध नमस्कार पूजान्वितं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया हरिपूर्णज्ञावाहनादि परिपूर्णं तदस्तु मे अनयाद्यावाहनादि षोडशोपचारपूजां समर्पयामि